सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मन्दस्मितता कुतः न? चीनादेशे बौद्धमतप्रचारः यदा प्रबलः आसीत् तदानीन्तनी घटना एषा। तत्र कश्चन विशालः बौद्धाश्रमः आसीत्। तस्मिन् सकलगुणसम्पन्नः प्रतिभाशाली बौद्धाचार्यः कश्चन अवसत्। कदाचित् सः बुद्धप्रतिमां कारयितुम् ऐच्छत्। बुद्धप्रतिमा अत्युत्कृष्टा भवेत्, महान् व्ययः भवेत् चेदपि चिन्ता न करणीया इति विचिन्त्य सः शिष्यान् आदिशत्। देशस्य प्रत्येकं गृहं गत्वा धनं सङ्गृह्य आगच्छन्तु इति। शिष्याः तथैव आचरितवन्तः। कदाचित् कश्चन शिष्यः 1,00,000 रूप्यकाणि सङ्गृह्य यदा प्रतिनिवर्तमानः आसीत् तदा काचित् बाला तत्समीपम् आगत्य अवदत्, आर्या, अहमपि 1 रूप्यकं दातुम् इच्छामि इति। तत् श्रुत्वा ताम् उपेक्षया पश्यन् सः शिष्यः, रे, तव 1 रूप्यकेण किम्? अस्माभिः कोटिशः रूप्यकाणां व्ययेन बुद्धस्य अप्रतिमा प्रतिमा निर्मास्यते। तत्र एतादृशस्य क्षुल्लकस्य नाणकस्य स्वीकारात् किं वा प्रयोजनं स्यात्? गच्छ इति उक्त्वा ततः गतवान्। एतस्य श्रवणात् नितरां खिन्ना सा बाला रुदती स्वगृहं गतवती। बहूनां प्रयासेन महान् धनराशिः सङ्गृहीतः। ततः प्रतिमानिर्माणारम्भः अपि आरब्धः। शिल्पिभिः महान् प्रयासः कृतः, किन्तु मूर्तेः मुखे प्रसन्नता तु न दृष्टा एव। शिल्पिनः तां प्रतिमां गालयित्वा पुनः निर्माणम् आरब्धवन्तः। पुनरपि पूर्वतनी एव स्थितिः। एतत् दृष्ट्वा सर्वे चिन्ताग्रस्ताः अभवन्। सर्वम् एतत् दृष्ट्वा बौद्धगुरुः अचिन्तयत्, निश्चयेन धनसङ्ग्रहणावसरे केनापि कोऽपि खेदितः इति भाति, अतः एव एवं भवति इति। ततः सः स्वशिष्यान् आहूय अपृच्छत्, भवत्सु केनापि धनसङ्ग्रहणसमये कस्यापि खेदः किं जनितः इति। एकैकः अपि अवदत् यत् मया कोऽपि न खेदितः इति। अन्ते कश्चन शिष्यः अवदत्, धनसङ्ग्रहसमये कदाचित् काचित् निर्धना बाला खिन्ना जाता आसीत्। तया 1 रूप्यकं दातुम् उद्यतम्। अल्पत्वात् तत् धनं मया न स्वीकृतम्, तस्मात् सा खिन्ना आसीत् इति। एवं तर्हि प्रतिमायाः मुखे मन्दहासम् आनेतुं न शक्तं यत् तस्य कारणम् एतत् एव। ताम् अन्विष्य ततः तत् रूप्यकम् आनीयताम्, तदा सर्वं सुष्ठु भविष्यति इति उक्त्वा बौद्धाचार्यः शिष्यं प्रेषितवान्। शिष्यः तां बालाम् अन्विष्य ततः रूप्यकनाणकं स्वीकृत्य आगतवान्। पुनरपि प्रतिमानिर्माणकार्यम् आरब्धम्। एतदवसरे अल्पेन एव कालेन अल्पेन एव श्रमेण च प्रतिमा प्रसन्नाकृतिमती अभवत्। एतद् दृष्ट्वा सर्वे सन्तुष्टाः।